ओम श्री गणेशाय नमः। अथ आदित्य कवचम्। ओम अस्य श्री आदित्य कवच स्तोत्र महामंत्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति च छन्दसि घृणीरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् पुष्टावपर्या भक्त्या बालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वौ नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत् प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयम् पुष्टावपर्या भक्त्या बालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वौ
नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षणे गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्याधिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत् प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयं पुष्टावपर्या भक्त्या बालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वौ नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षणे गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत् प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं
तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या कालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो कालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत्प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या कालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ
हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्याधिविर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयम् पुष्टावपर्या भक्त्या बालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैः परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्याधिविर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत्प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास
प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयम् पुष्टावपर्या भक्त्या कालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वौ नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो कालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत्प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयम् पुष्टावपर्या भक्त्या कालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः
भास्करः पातु हस्तौ, हृदयं पातु भानुमान्, मध्यमं च पातु सप्तास्वौ, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु शिक्षिणी, गुरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जङ्घे पातु च मार्तण्डो, कलं पातु दिशांपतिः, आदौ प्रधनः सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मक स्वामिन् नारायण जगत्पते, अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः, स्तोत्रेणानेन सन्तुष्टो बालखिल्याधिविर्वृतः, साक्षाद् वेदमयो देवो तथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि, कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा, वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च, ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं, यत्प्रधानं शुक्लाख्यं वेदरूपमनामयं, शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकं, मुनिमध्यापयामास प्रथमं सविता स्वयं, तेन प्रथम दत्तेन वेदेन परमेश्वरः, याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्योऽभवत् तदा, ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ, इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम्, यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते, वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात्, उदयाचलमागत्य वेदरूपमनामयम्, पुष्टावपर्या भक्त्या बालखिल्यादिभिर्वृतम्, देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं, ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा, घृणिः पातु शिरोदेशं, सूर्यः फालं च पातु मे, आदित्यो लोचने पातु, श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः, अर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः, कण्ठं पातु विभावसुः, स्कन्धौ गृहपतिः पातु, भुजौ पातु प्रभाकरः, भास्करः पातु हस्तौ, हृदयं पातु भानुमान्, मध्यमं च पातु सप्तास्वौ, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु शिक्षिणी, गुरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जङ्घे पातु च मार्तण्डो, कलं पातु दिशांपतिः, आदौ प्रधनः सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मक स्वामिन् नारायण जगत्पते, अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः, स्तोत्रेणानेन सन्तुष्टो बालखिल्याधिविर्वृतः, साक्षाद् वेदमयो देवो तथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि, कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा, वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च, ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं, यत्प्रधानं शुक्लाख्यं वेदरूपमनामयं, शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम्,
मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथम दत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा। ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम्। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमावपनुयात्। उदयाचलमागत्य वेदरूपमनामयम्। पुष्टावपर्या भक्त्या कालखिल्यादिभिर्वृतम्। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम्। ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा। धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। हस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यमं च पातु सप्तास्वौ नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी। गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो कलं पातु दिशांपतिः। आदौ वृधनः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो कालखिल्यादिभिर्वृतः। साक्षाद् वेदमयो देवो तथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं। यत्प्रधानं शुक्लाख्यं वेदरूपमनामयम्। शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम्। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथम दत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा। ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम्। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमावपनुयात्। उदयाचलमागत्य वेदरूपमनामयम्। पुष्टावपर्या भक्त्या कालखिल्यादिभिर्वृतम्। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम्। ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा। धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु
भुजौ पातु प्रभाकरः भास्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वौ नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्याधिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत् प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृतो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयं पुष्टावपर्या भक्त्या बालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः भास्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वौ नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत् प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं
तत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या कालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा धृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः हस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यमं च पातु सप्तास्वौ नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्षिणी गुरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्तण्डो कलं पातु दिशांपतिः आदौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो कालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो तथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्राह्मणा स्थापितं पूर्वं जातयाम विवर्जितं यत् प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं तत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमावपनुयात्।